उच्छिष्टगणेशस्तवराजः। श्रीगणेशाय नमः। देवी उवाच पूजान्ते ह्यनया स्तुत्या स्तुवीतगणनायकं नमामि देवं सकलार्थदं तं सुवर्णवर्णं भुजगोपवीतं गजाननं भास्करमेकदन्तं लम्बोदरं वारिवासनं च केयुरिनं हारकिरीटजुषं चतुर्भुजं पाशवराभयानि श्रुणिं च हस्तं गणपं त्रिनेत्रं सचामरश्रीयुगलेन युक्तं श्रुणिवहन्तं षडक्षरात्मनमनल्पभूषं मुनीश्वरैर्भार्गवपूर्वकैश्च संसेवितं देवमनाथकल्पं रूपं मनोज्ञं शरणं प्रपद्ये वेदान्तवेद्यं जगतामधीशं देवादिवन्दं सुकृतैकगम्यं स्तम्भे रमास्यं ननु चन्द्रचूडं विनायकं तं शरणं प्रपद्ये नवचन्द्रचूडं भवाख्यादावानलदह्यमानं भक्तं स्वकीयं परिषिञ्चते यः गण्डस्तुताम्बोबीरनन्यतुल्यं वन्दे गणेशं च तमोरिनेत्रं तमालनीलं शिवास्य मौलावलोक्य चन्द्रं सुषण्डया मुग्धतया स्वकीयं भग्रं विषाणं परिभाव्य चित्ते आकृष्टचन्द्रो गणपोऽवतान्नः पितुर्जटाजूटतटे सदैव भागीरथीं तत्र कुतूहलेन विलोक्य भागीरथीं विहर्तुकामः स महीद्रपुत्र्या निवारितः पातु सदा गजास्यः लम्बोदरो देवकुमारसङ्गैः क्रीडन् कुमारं जितवान् निजेन करेण चोत्तोल्य ननर्तरं रम्यं दन्तावलास्यो भवतः न स पास्यात् आगत्य योच्छैर्हरिणाभिपद्मं ददर्श तत्राशु करेण तच्च उद्वर्तुमिच्छ विन्ववादवाक्यं मुमोच भूत्वा चतुरो गणेश विधिचाटुवाक्यं निरन्तरं संस्कृतदानपट्टे लग्रां तु गुञ्जद्भ्रमरावलीं वयं श्रीश्रोत्रतालैरपासारयन्तं स्मरेद्गजास्यं निजस्य रोजे विश्वेशमौलिस्थितजह्नुकन्यां जलं गृहीत्वा निजपुष्करेण हरं सलीलं पितरं स्वकीयं प्रपूजयन् हस्तिमुखसपायात् स्तम्भे रमास्यं गुसृणाङ्गरागं सिन्दूरपूरारुणकान्तकुम्भं कुचन्दनाश्लिष्टकरं गणेशं ध्यायेत् स्वचविते सकलेष्टदं तं श्रीभीष्ममातुर्निजपुष्करेण जलं समादाय कुचौ स्वमातुः प्रक्षालयामास पडास्य पीतौ स्वार्थं मुदेसौ कलबाननोऽस्तु सिञ्जामनागं शिशुभावमाप्तं केनापि सत्करणतो दरित्र्यां वक्तारमाद्यं नियमादिकानां लोकैकवन्दं प्रणमामि विघ्नं विघ्ननाशनमित्यर्थः आलिङ्गितं चारुरुचा मृगाक्षया सम्भोगलोलं मदविघ्नलाङ्गं विघ्नोगविध्वंसनशक्तमेकं नमामि कान्तं द्विरदाननं तं हेरम्बबुद्ध्यद्रविकोटिकान्तः पञ्चाननेनापि विचुम्बितास्यः मुनीन् सुरान् भक्तजनाश्च सर्वा पातुरत्यासु सदा गजास्यः द्वैपायनोक्तानि च निश्चयेन स्वदन्तकोट्या निखिलं लिखित्वा द्वैपायनोक्तं सुविचार्य तेन दन्तं पुराणं शुभबिन्दुमौलिस्तपोभिरुग्रं मनसा स्मरामि सुतमिन्दुमौलेस्तमग्ररूपं क्रीडातटान्ते जलदाविभासे वेलाजले लम्बपतिप्रभीतः विचिन्तकस्येति सुरास्तदातं विश्वेश्वरं वाग्भिरभिष्टुवन्ति वाचां निमित्तं च निमित्तमाद्यं पदं त्रिलोक्या मदत्स्तुतीनां सर्वैश्च वन्दं च तस्य वन्दः स्थानो परं रूपमसौ स पायात् इमां स्तुतियः पठतीह भक्त्या समाहितप्रीतिरतीव शुद्धः संसेव्यते चेन्दिरया नितान्तं दारिद्र्यसङ्गं च विदारयेन्नः इति श्रीरुद्रयामालमन्त्रे हरगौरी संवादे उच्छिष्टगणेशस्तोत्रं समाप्तम्।